सीतास्ते यत्र तरंग चामरैः नद्यौ विभाते मुनिभानुकन्यके नीलातपत्रं वटैव साक्षात् स तीर्थराजो जयति प्रयागः। श्रुति प्रमाणं स्मृतयः प्रमाणं पुराणमप्यत्र परं प्रमाणं यत्रास्ति गंगा यमुना प्रमाणं स तीर्थराजो जयति प्रयागः। धर्मेणैव जगत् सुरक्षितमिदं धर्मो धराधारकः धर्माद् नास्ति न किंचिदस्ति भुवने धर्माय तस्मै नमः। भारतवर्षमिदम् अनेकविध धर्म परंपराणाम् आश्रयभूतो देशोऽस्ति। कुम्भः विश्वधर्म सम्मेलनस्य महान् अवसरः विद्यते। कुम्भोत्सवः न केवलं भारतस्य अपितु सम्पूर्ण विश्वस्य अत्यन्तम् अद्भुतम् अलौकिकम् आध्यात्मिकम् दिव्यम् भव्यम् च पर्वस्ति। विश्वविश्रुते धार्मिकोत्सवेऽस्मिन् न केवलं भारतात् अपितु विश्वस्य विभिन्नेभ्यः भागेभ्यः नराः नार्यश्च पवित्र संगमे स्नानं विधाय भुक्तिं मुक्तिं च प्राप्नुवन्ति। मानवैः सह देवाः अपि स्वर्गलोकात् आगत्य अस्यां धरायां स्नानं कुर्वन्ति इति शास्त्र प्रमाणम्। भारते वैदिक कालादेव कुंभ परंपरा प्रचलति। अयम् उत्सवः अमृतपानस्य अमृत स्नानस्य च पुण्यकालः। कुंभ शब्दस्य अर्थः एवं विधीयते। कु पृथिवीम् उम्भति पूरयति मंगलेन ज्ञानामृतेन वा। कु कुत्सितम् उम्भति पापानि नाशयति च। कुः पृथिवी उम्यते लघ्वीक्रियते पाप प्रक्षालनेन वा। कुं भाययति दीप्यति पृथिव्याः शोभा। कम सुखम ब्रह्म तद उम्भति प्रयच्छतीति कुंभः। भारतीय संस्कृतौ परंपरासु च कुंभमेलापकस्य अत्यन्तं विशिष्टं महत्त्वमस्ति। कुंभमेलायाः चत्वारो भेदाः सन्ति। कुंभः अर्धकुंभः पूर्णकुंभः महाकुंभश्चेति। देशस्य चतुर्षु स्थानेषु एवं तीर्थराज प्रयागे हरिद्वारे उज्जैन्यां नासिके च महता वैभवेन कुंभमेलायाः आचरणं जनाः कुर्वन्ति। प्रत्येकस्मिन् तीर्थस्थले प्रति 12 वर्षाणाम् अनन्तरम् एकः पूर्णकुंभयोगः आयाति। 6 वर्षे अर्धकुंभः भवति। कुंभमेलायाः सम्बन्धः सागरमन्थनेन सह अस्ति। पुराणानुसारं यदा देवदानवाः परस्परं मिलित्वा समुद्रमन्थनम् अकुर्वन् तदा अमृतकुंभः घटः प्रादुर्भूतः। अमृतकुंभविषयकं युद्धं देवदानयोर्मध्ये 12 दिनानि यावत् प्राचलत्। अस्मिन् युद्धप्रसङ्गे अमृतकलशस्य केचन बिन्दवः पृथिव्यां 4 स्थलेषु पतिताः। धर्मशास्त्रे कुंभस्य एवं महात्म्यम् उक्तम्। देवदानव संवादे मथ्यमाने महोदधौ उत्पन्नोऽसि तदा कुंभः विद्युतो विष्णुना स्वयं। त्वत्त्वये सर्वतीर्थानि देवा सर्वे त्वयि स्थिताः त्वयि तिष्ठन्ति भूतानि त्वयि प्राणा प्रतिष्ठिताः। शिवः स्वयं त्वमेवासि विष्णुस्त्वं च प्रजापतिः आदित्या वसवो रुद्रा विश्वे देवा सपैत्रिकाः त्वयि तिष्ठन्ति सर्वेऽपि यतः कामफलप्रदाः। एवं प्रकारेण चतुर्थस्थलेषु कुंभस्य निर्णयः वर्तते। स्कंद पद्म पुराणयोः प्रयागस्थ कुंभ विषये एवं उक्तम्। वृषराशिगते जीवे मकरे चंद्रभास्करौ अमावास्यां तथा योगः कुंभाख्य तीर्थनायकौ। मकरे च दिवानाथे वृषराशिगते गुरौ प्रयागे कुंभयोगो वै माघमासे विदुक्षये। उज्जैन्यां कुंभकालस्य अयं निर्णयः विद्यते। घटे सूरिः शशि सूर्यः कुह्वां दामोदरे यदा धरायां च भवेत् कुंभो जायते खलु मुक्तिदः। हरिद्वारे कुंभस्य अयं निर्णयः। पद्मिनी नायके मेषे कुंभ राशिगते गुरौ गंगाद्वारे भवेत् योगः कुंभ नामा तदुत्तमः।
अन्ते च नासिके कुम्भस्य अयं कालः निर्णीतः वर्तते। मेषराशिगते सूर्ये सिंहराशौ बृहस्पतिः गोदावर्यां भवेत् कुम्भो जायते खलु मुक्तिदः। एवं चतुर्षु तीर्थस्थलेषु प्रति 12 वर्षम् आयोजिता कुम्भमेला विश्वस्य कोटि भक्तान् आकर्षयति। तीर्थराज प्रयागस्य महात्म्यम् अनिर्वचनीयम् अस्ति। एवं यथा उक्तं ग्रहाणां च यथा सूर्यो नक्षत्राणां यथा शशि तीर्थानामुत्तमं तीर्थं प्रयागाख्यम् अनुत्तमम्। प्रयाग सदृशं तीर्थम् अक्षयवट समो वटः त्रिवेणी सदृशं क्षेत्रं त्रैलोके नास्ति किंचित्। प्रयागः तीर्थराजः कथ्यते। विश्वस्य सर्वाण्यपि तीर्थस्थलानि तस्यैव अधीनानि सन्ति। प्रत्येकं माघ मासे यदा सूर्यः मकरस्थे भवति तदा देवाः नराः नार्यः महामण्डलेश्वराः साधवः भक्ताः किन्नराः नागाः गन्धर्वाः आबालवृद्धाश्च त्रिवेणी स्नानं कृत्वा जन्मजन्मान्तरस्य कल्पकल्पान्तरस्य च विविधेभ्यः पापेभ्यः मुक्ताः भवन्ति। त्रिवेणी स्नानस्य इदं फलम् अस्ति। बृहद् नारदीय पुराणे सुतेन एका कथा कथिता। एकदा महर्षि नारदेन ऋषि सौनकः पृष्टः यत् भुवि सर्वोत्तमं तीर्थक्षेत्रं किमस्ति। तदा सौनक मुनिः नारदम् अब्रवीत् क्षेत्राणाम् उत्तमं क्षेत्रं तीर्थानां च तथोत्तमं गंगा यमुनयोर्योगं वदन्ति परमर्षयः। सीतासितोदकं तीर्थं ब्रह्माद्या सर्वदेवताः मनयो मनवश्चैव सेवन्ते पुण्यकांक्षिणः। अपि च गंगा पुण्यनदी गेया यतो विष्णुत्पदोद्भवा रविजा यमुना ब्रह्मस्तयो योगः शुभावः। स्मृतार्तिर्नाशिनी गंगा नदीनां प्रवरा मुनेः सर्वपापक्षयकरी सर्वोपद्रवनाशिनी। यानि क्षेत्राणि पुण्यानि समुद्रान्ते महीतले तेषां पुण्यतमं गेयं प्रयागाख्यं महामुने। त्रिवेणी माधवं सोमं भारद्वाजं च वासुकिं वन्दे अक्षयवटं शेषं प्रयागं तीर्थनायकम्। विश्वेश्वरस्त्रिशूलाग्रे काशीमारोप्य सत्वरं तिष्ठति प्रलयस्य मूले नृत्यन् प्रहर्षितः। तीर्थराज प्रयागस्थ वटवृक्षस्य महत्त्वं पद्मपुराणे एवं वर्णितमस्ति। ब्रह्माण्डे अक्षयवट समो वृक्षो नास्ति। अखिल ब्रह्माण्ड नायकः आदिपुरुषः पादांगुष्ठं करे धृत्वा भुवनत्रयं संहृत्य च शेते। प्रयाग सदृशं तीर्थम् अक्षयवट समो वटः त्रिवेणी सदृशं क्षेत्रं त्रैलोक्ये नास्ति किंचित्। करारविन्देन पदारविन्दं मुखारविन्देन विनिवेशयन्तं वटस्य पत्रस्य पुटे शयानं बालं मुकुन्दं शीर्षा नमामि। देवादेव महादेवोऽपि स्वीये शूलाग्रे काशीम् आरोप्य प्रलयकाले तिष्ठति। एवं प्रकारेण प्रलयकालेऽपि वटवृक्षस्य प्रार्थनया महादेवेन इयं काशी रक्षिता। तस्मिन् काले वटे सर्वे प्रार्थयन्ति मक्षयं पूजयन्ति नमस्यन्ति गृह्णन्ति च पुरस्थिता। एवं सर्वे तं विशिष्ट वृक्षं नमन्ति प्रार्थयन्ति च जगद्रक्षणाय। वटमूलं समासाद्य यस्तु प्राणान् विमुञ्चति स्वर्गलोकानतिक्रम्य रुद्रलोकं स गच्छति। कूर्मपुराणे वटवृक्षस्य अधः यः भक्तः प्राणान् विमुञ्चति स स्वर्गलोकं रुद्रलोकं च प्राप्नोति। अक्षयवटस्य दर्शनेन विना त्रिवेणी स्नानस्य फलं पूर्णं न प्राप्यते। गंगा हिमालयात् निर्गच्छन्ति ततः प्रयागमागत्य यमुना सरस्वतीभ्यां मिलति। गंगा नदी सर्वासां नदीनां श्रेष्ठा कथ्यते। यथा गंगा गंगेति यो ब्रूयात् योजनानां शतैरपि मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति। पंडितराज जगन्नाथेन गंगालहर्यां मातुः गंगायाः महिमानम् एवं वर्णयति। समृद्धं सौभाग्यं सकल वसुधाया किमपि तत् महेश्वर्यं लीला जनित जगतः खंड परशोः। श्रुतीनां सर्वस्वं सुकृतमथ मूर्तं सुमनसा सुधा सौंदर्यं ते सलिलमशिवं नः शमयतु। पंडितराज जगन्नाथः मातरं गंगाम् एवं प्रार्थयति। अस्माकम् अशुभं शमयतु दूरीकरोतु।
पंडितराज जगन्नाथः मातरं गंगाम् एवं प्रार्थयति, तव जलम् अस्माकम् अशुभं शमयतु दूरीकरोतु। सलिलम् इत्युक्ते सकलवसुधायाः समृद्धम् इदं गंगाजलम्। भगवान् खण्डपरशुः अस्ति इत्युक्ते यस्य परशु सर्वान् शत्रून् खण्डयति सः सम्पूर्ण जगतः स्वस्य लीलया जनितवान् अस्ति। अतः तादृशस्य शिवस्य महत् किंचित् ऐश्वर्यं यत् अस्ति तत् गंगाजलमेव अस्ति। श्रुतीनां वेदानां सर्वस्वम् इदं गंगाजलमस्ति। सुमनसः देवानां सर्वं पुण्यं यदि एकत्र संग्रहितं क्रियते तदा पुण्यं गंगाजलमेव। तादृश भवत्याः जलम् अस्माकं मङ्गलम् अशिवं शमयतु इति। वराहपुराणे गंगा शब्दस्य व्युत्पत्ति एवमस्ति। गां गता सा गंगा इत्युक्ते गां पृथिवीं प्रति गता। एवं देवी सुरेश्वरी भगवती गंगे त्रिभुवन तारिणी तरल तरंगे शंकर मौलि विहारिणि विमले मम मति रस्तां तव पद कमले। महाकुंभे त्रिवेणी स्नानस्य महत्फलं भवति। अश्वमेध सहस्राणि वाजपेय शतानि च लक्षं प्रदक्षिणां भूमे कुंभस्नाने तत्फलम्। सहस्रं कार्तिके स्नाने माघे स्नानं शतानि च वैशाखे नर्मदाकोट्यां कुंभस्नानेन तत्फलम्। अपि च वेपन्ते सर्वपापानि कुंभस्नानेन समागमे नाशकालम् अयोऽस्माकं यदि स्नास्यति वारिणि। नृणां जन्मन्तराभ्यासात् कुंभस्नानं मतिर्भवेत् आध्यात्मकौशलं जन्माभ्यासाद्यया नृप। इत्युक्ते कुंभस्नान समये सर्वाणि पापानि वेपन्ते कंपन्ते च बहूनां जन्मनां कृतं पापं नश्यति अक्षयफलं च अश्नुते नरः। अपि च कुंभमेलायां शाही स्नानं भवति। अधुना शाही स्नानं राजस्नाने परिवर्तितम् अस्ति। अधुना वयं शाही स्नानस्य अपरं नाम राजस्नानम् इति वदामः। अतः इदं राजस्नानं महता वैभवेन संगम तटे भवति। एतस्मिन् क्रमे प्रथमं राजस्नानं पौषपूर्णिमा अवसरे, द्वितीयं राजस्नानं मकरसंक्रान्तौ, तृतीयं राजस्नानं मौनी अमायां तथा च वसंत पंचम्यां चतुर्थ राजस्नानं भविष्यति। शाही स्नानेन राजस्नानेन च सर्वपापप्रशमनं भवति। सर्वाः इच्छाः पूर्णाः भविष्यन्ति। राजस्नाने प्रमुखाणाम् अखाडानां परम्परायाः नागाः साधवः रथेषु अश्वेषु गजेषु आरूढाः सन्तः करे शास्त्रं शस्त्रं च धृत्वा शंख नगाड़ा घोषयंत्र वादनं कुर्वन्तः राष्ट्रस्य मंगलकामनया विश्वकल्याणाय धर्म संस्थापनाय सर्वे भवन्तु सुखिनः च इति धिया नृत्यन्तः गायन्तः शोभायात्रां कुर्वन्ति। सर्वे महामण्डलेश्वराः अखाडायाः सन्तः स्वध्वजं चिह्नैः सह संगम स्नानाय पेशवाई इत्युक्ते नगर प्रवेशं कुर्वन्ति। अन्ते सर्वे महामण्डलेश्वराः नागाः सन्यासिनश्च स्वस्व परम्परानुसारं संगमे स्नानं कुर्वन्ति। एतद् अलौकिकं दृश्यम् अत्यन्तं भव्यं सुखदं च भवति। संगम तटे मासपर्यन्तं कल्पवासोऽपि भवति। तत्र भारतस्य विविधेभ्यः राज्येभ्यः मुमुक्षवः कल्पवासे नित्यं ब्रह्मवेलायामुत्थाय स्नानं दानं जपं होमं